नवनारसिंहमङ्गलशासनम् ज्वालालक्ष्मीनरसिंहस्वामिः हिरण्यस्तम्भसम्भूति प्रख्यातपरमात्मने प्रह्लादार्ते मुषेज्वाला नारसिंहाय मङ्गलम्। अहोबिलनरसिंहस्वामिः गरुडाद्रिगुहागेः गजकुण्डसरस्तटे हिरण्यस्ताण्डवहङ्कार हारिसिंहाय मङ्गलम्। मालोलनरसिंहस्वामिः वार्जितावारितभयैः वाणीपतिमुखैश्वरैः महीताय महोदार मालोलायस्तु मङ्गलम्। वराहनरसिंहस्वामिः वराहकुण्डे मेदिनै वराहार्तप्रदायिने दन्तलग्नहिरण्याक्ष दंष्ट्रसिंहाय मङ्गलम्। कारञ्जनरसिंहस्वामिः गोहिरण्यनिर्विण्णगोविलज्ञानदायिने प्रभञ्जनशुनाशीर रञ्जकायास्तु मङ्गलम्। भार्गवनरसिंहस्वामिः भार्गवाख्यतपस्वीश भावना भावितात्मने अक्षय्यधीरधीरश्च भार्गवायास्तु मङ्गलम्। योगानन्दनरसिंहस्वामिः चतुराननचेतोक्तचित्रभानुस्वरूपिणे वेदाद्रिगह्वरस्ताय योगानन्दाय मङ्गलम्। छत्रवटनरसिंहस्वामिः हाहागुह्वाख्यगन्धर्व गीतगीतहृतात्मने भवहन्तु दशच्छत्रवट सिंहाय मङ्गलम्। पावननरसिंहस्वामिः भारद्वाजमहायोगी महापातकहारिणे तापनीयरहस्यार्थ पावनायास्तु मङ्गलम्। मङ्गलशासनमिदं वाणीवासमुनीरितं महनीयं पठन् शृण्वन् मङ्गलायतनं भवेत्।